श्रीरामद्वादशनामस्तोत्रम्। अस्य श्रीरामद्वादशनामस्तोत्रमहामन्त्रस्य निटिलाक्षो भगवान् ऋषिः अनुष्टुप् छन्दः। श्रीरामचन्द्रो देवता श्रीरामचन्द्रप्रीत्यर्थे जपे विनियोगः। प्रथमं श्रीधरं विद्याद्वितीयं रघुनायकं तृतीयं रामचन्द्रं च चतुर्थं रावणान्तकं पञ्चमं लोकपूज्यं च षष्ठमं जानकीपतिं सप्तमं वासुदेवं च श्रीरामं चाष्टमं तथा नवमं दुर्वादलश्यामं दशमं लक्ष्मणाग्रजम् एकादशं च गोविन्दं द्वादशं सेतुबन्धनं द्वादशैतानि नामानि यः पठेत् श्रद्धयान्वितः अर्धरात्रे तु द्वादश्यां कुष्ठदारिद्र्यनाशनम् अरण्ये चैव सङ्ग्रामे अग्नौ भयनिवारणं ब्रह्महत्यासुरापानं गोहत्यादिनिवारणं सप्तवारं पठे नित्यं सर्वारिष्टनिवारणं ग्रहणे च जले स्थित्वा नदीतीरे विशेषतः अश्वमेधशतं पुण्यं ब्रह्मलोके गमिष्यति इति श्रीस्कन्दपुराणे उत्तरखण्डे श्री उमामहेश्वरसंवादे श्रीरामद्वादशनामस्तोत्रं सम्पूर्णम्।